एकून विंशति ही पाठः मेरा परिचय मेरा परिवार यह है मेरे सुख का आधार मम परिवारः एषः मम परिवारः अस्ति अस्मिन् परिवारे सप्त सदस्याः सन्ति सर्वे स्नेहेन वसन्ति मम पितामहः प्रतिदिनं समाचारपत्रं पठति पितामही च प्रतिदिनं देवालयं गच्छति मम जनकः एकस्मिन् कार्यालये लिपिकपदे कार्यरतः अस्ति मम माता एका गृहिणी अस्ति सा अस्मभ्यं सुस्वादुः भोजनं पचति सा प्रातःकाले सर्वेभ्यः उष्णं चायपेयं प्रातराशं च अपि ददाति सा गृहस्य सर्वाणि कार्याणि समयेन करोति यदा कदा सा माम् अपि पाठयति मम अनुजः मन्दं मन्दं हसति मम नाम आलोकः अस्ति अहं षष्टम्यां कक्षां पठामि मह्यं क्रिकेटक्रीडा अतीवं रोचते मम अनुजा शीला तृतीयायां कक्षायां पठति सा सर्वेषां प्रिया अस्ति वयम् अवकाशेषु भ्रमणाय अपि गच्छामः अयं परिवारः अस्मान् सद्व्यवहारम् अपि शिक्षयति मम परिवारः एकः शोभनः परिवारः अस्ति।